ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. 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 అస్య ప్రథమ చరిత్రస్య అస్య ప్రథమచరిత్రస్య అస్య ప్రథమచరిత్రస్య అస్య ప్రథమచరిత్రస్య బ్రహ్మా ఋషిః బ్రహ్మా ఋషిః బ్రహ్మా ఋషిః బ్రహ్మా ఋషిః మహాకాళీ దేవత మహాకాళీ దేవత మహాకాళీ దేవత మహాకాళీ దేవత గాయత్రీశ్చందః గాయత్రీశ్ఛందః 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 నందా శక్తిః నందాశక్తిః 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 రక్తదంతికా బీజం రక్తదంతికా బీజం రక్తదంతికా బీజం రక్తదంతికా బీజం అగ్నిస్తత్వం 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 ఋగ్వేదస్వరూపం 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 శ్రీమహాకాళీ ప్రీత్యర్థం శ్రీమహాకాళీ ప్రీత్యర్థం శ్రీమహాకాళీ ప్రీత్యర్థం శ్రీమహాకాళీ ప్రీత్యర్థం ధర్మార్థం జపే వినియోగః ధర్మార్థం జపే వినియోగः ధర్మార్థం జపే వినియోగः ధర్మార్థం జపే వినియోగः ధ్యానం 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 ఖడ్గం చక్రగదేషు ఖడ్గం చక్రగదేషు ఖడ్గం చక్రగదేషు ఖడ్గం చక్రగదేషు చాపపరిఘాన్ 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 శూలం భుషుండీం శిరః శూలం భుషుండీం శిరః శూలం భుషుండీం శిరః శూలం భుషుండీం శిరః శంఖం సందధతీం శంఖం సందధతీం శంఖం సందధతీం శంఖం సందధతీం కరైస్త్రినయనాం करैस्त्रिनयनां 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 సర్వాంగభూషావృతాం सर्वाङ्गभूषावृतां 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 నీలాస్మద్యుతిమాస్య नीलाश्मद्युतिमास्य नीलास्मद्युतिमास्य नीलाश्मद्युतिमास्य పాదదశకాం पाददशकां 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 సేవే మహాకాళికాం सेवे महाकालिकां सेवे महाकालिकां सेवे महाकालिकां యామస్తౌత్ यामस्तौत् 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 స్వపితే హరౌ కమలజో स्वपिते हरौ कमलजो स्वपिते हरौ कमलजो स्वपिते हरौ कमलजो హంతుం మధుం కైటభం हन्तुं मधुं कैटभम् हन्तुं मधुं कैटभम् हन्तुं मधुं कैटभम् ఓం నమశ్చండికాయై
ॐ नमः चण्डिकायै ॐ नमः चण्डिकायै ॐ नमः चण्डिकायै ॐ ऐं मार्कण्डेय उवाच ॐ ऐं मार्कण्डेय उवाच ॐ ऐं मार्कण्डेय उवाच ॐ ऐं मार्कण्डेय उवाच सावर्णिः सूर्यतनयो सावर्णिः सूर्यतनयो सावर्णिः सूर्यतनयो सावर्णिः सूर्यतनयो Visarga followed by sa will become is sound. So savarnis suryatanayo. सावर्णिः सूर्यतनयो सावर्णिः सूर्यतनयो सावर्णिः सूर्यतनयो यो मनुः कत्यतेष्टमः यो मनुः कत्यतेष्टमः यो मनुः कत्यतेष्टमः यो मनुः कत्यतेष्टमः निशामय तदुत्पत्तिम् निशामय तदुत्पत्तिम् निशामय तदुत्पत्तिम् निशामय तदुत्पत्तिम् विस्तरात् गदतो मम विस्तरात् गदतो मम विस्तरात् गदतो मम विस्तरात् गदतो मम महामायानुभावेन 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 यथा मन्वन्तरादिपः यथा मन्वन्तराधिपः यदा मन्वन्तराधिपः यथा मन्वन्तराधिपः स बभूव महाभागस् स बभूव महाभागस् स बभूव महाभागस् स बभूव महाभागस् सावर्णिस्तनयोरवेः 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 स्वारोचिषेऽन्तरे पूर्वम् स्वारोचिषेऽन्तरे पूर्वम् स्वारोचिषेऽन्तरे पूर्वम् स्वारोचिषेऽन्तरे पूर्वम् चैत्रवंशसमुद्भवः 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 सुरथो नाम राजाभूत् सुरथो नाम राजाभूत् सुरथो नाम राजाभूत् सुरथो नाम राजाभूत् समस्ते क्षितिमण्डले समस्ते क्षितिमण्डले समस्ते क्षितिमण्डले समस्ते क्षितिमण्डले तस्य पालयतः सम्यक् तस्य पालयतः सम्यक् तस्य पालयतः सम्यक् तस्य पालयतः सम्यक् प्रजाः पुत्राणि वौरसान् प्रजाः पुत्राणि वौरसान् प्रजाः पुत्राणि वौरसान् प्रजाः पुत्राणि वौरसान् बभूवुः शत्रवो भूपा बभूवुः शत्रवो भूपाः बभूवुः शत्रवो भूपाः बभूवुः शत्रवो भूपाः कोला विद्वंसिनस्तदा कोला विध्वंसिनस्तदा कोला विध्वंसिनस्तदा कोला विध्वंसिनस्तदा तस्य तैरभवद्युद्ध तस्य तैरभवद्युद्ध तस्य तैरभवद्युद्ध तस्य तैरभवद्युद्ध मतिप्रबलदण्डिनः मतिः प्रबलदण्डिनः मतिप्रबलदण्डिनः मतिप्रबलदण्डिनः
So the mati, wherever you see this akshara pra, the previous akshara you need to hold. Mati prabaladhandinaha. There's a difference. Mati prabaladhandinaha and mati prabaladhandinaha. So you have to hold that. Mati prabaladhandinaha. मतिः प्रबलदण्डिनः मतिः प्रबलदण्डिनः मतिः प्रबलदण्डिनः न्यूनैरपि सतैर्युद्धे न्यूनैरपि सतैर्युद्धे न्यूनैरपि सतैर्युद्धे न्यूनैरपि सतैर्युद्धे कोला विद्वंसिभिर्जितः कोलाविध्वंसिभिर्जितः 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 ततः स्वपुरमायातो ततः स्वपुरमायातो ततः स्वपुरमायातो ततः स्वपुरमायातो निजदेशाधिपोऽभवत् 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 आक्रान्तः स महाभागस् आक्रान्तः स महाभागस् आक्रान्तः स महाभागस् आक्रान्तः स महाभागस् तैस्तदा प्रबलारिभिः तैस्तदा प्रबलारिभिः तैस्तदा प्रबलारिभिः तैस्तदा प्रबलारिभिः अमात्यैर्बलिभिर्दुष्टैर् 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 दुर्बलस्य धुरात्मभिः दुर्बलस्य दुरात्मभिः दुर्बलस्य दुरात्मभिः दुर्बलस्य दुरात्मभिः कोशो बलं चापहृतम् कोशो बलं चापहृतम् कोशो बलं चापहृतम् कोशो बलं चापहृतम् तत्रापि स्वपुरे ततः तत्रापि स्वपुरे ततः तत्रापि स्वपुरे ततः तत्रापि स्वपुरे ततः ततो मृगया व्याजेन ततो मृगया व्याजेन ततो मृगया व्याजेन ततो मृगया व्याजेन हृतस्वाम्यः स भूपतिः हृतस्वाम्यः स भूपतिः हृतस्वाम्यः स भूपतिः हृतस्वाम्यः स भूपतिः एकाकी हयमारुह्य एकाकी हयमारुह्य एकाकी हयमारुह्य एकाकी हयमारुह्य. So for others, the here, ruhya sound should be pronounced as her first, here, and year in the end. So hayamaruhya, her and year sound joined together, H-Y-A. Hayamaruhya, it goes like that. Jagamagahanam vanam. जगामगहनं वनं जगामगहनं वनं जगामगहनं वनं सतत्राश्रममद्राक्षीद् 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 द्विजवर्यस्य मेधसः द्विजवर्यस्य मेधसः द्विजवर्यस्य मेधसः
द्विजवर्यस्य मेधसः प्रशान्तश्वापदाकीर्णम् प्रशान्तस्वापदाकीर्णम् प्रशान्तस्वापदाकीर्णम् प्रशान्तश्वापदश्व प्रशान्तश्वापदाकीर्णम् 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 मुनिः शिष्योपशोभितम् मुनिः शिष्योपशोभितम् मुनिः शिष्योपशोभितम् मुनिः शिष्योपशोभितम् तस्थौ कञ्चित् सकालम् च तस्थौ कञ्चित् सकालं च तस्थौ कञ्चित् सकालं च तस्थौ कञ्चित् सकालं च मुनिना तेन सत्कृतः मुनिना तेन सत्कृतः मुनिना तेन सत्कृतः मुनिना तेन सत्कृतः इतश्चेतश्च विचरम् इतश्चेतश्च विचरन्स् इतश्चेतश्च विचरन्स् इतश्चेतश्च विचरन्स् तस्मिन् मुनिवराश्रमे तस्मिन् मुनिवराश्रमे तस्मिन् मुनिवराश्रमे तस्मिन् मुनिवराश्रमे सोचिन्तयत्तथा तत्र सोचिन्तयत्तदा तत्र सोचिन्तयत्तदा तत्र सोचिन्तयत्तदा तत्र मम त्वाकृष्टमानसः मम त्वाकृष्टमानसः मम त्वाकृष्टमानसः मम त्वाकृष्टमानसः मत्पूर्वैः पालितं पूर्वम् मत्पूर्वैः पालितं पूर्वम् मत्पूर्वैः पालितं पूर्वम् मत्पूर्वैः पालितं पूर्वम् मया हीनं पुरं हि तत् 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 मद्भृत्यैस् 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 तैर्सदद्वृत्तैर् तैर्सदत्वृत्तैर् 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 धर्मतः पाल्यते न वा धर्मतः पाल्यते न वा धर्मतः पाल्यते न वा धर्मतः पाल्यते न वा For others, visarga followed by a pa will become the father, F as in father sound. Dharmataf palyate nava. Wherever you see the visarga followed by a pa, it will be the F as in father sound. न जाने सप्राधानो मे न जाने सप्रधानो मे न जाने सप्रधानो मे न जाने सप्रधानो मे शूरो हस्ति सदा मदः शूरो हस्ति सदा मदः शूरो हस्ति सदा मदः शूरो हस्ति सदा मदः मम वैरिवशं यातः मम वैरिवशं यातः मम वैरिवशं यातः मम वैरिवशं यातः कान् भोगानुपलप्स्यते कान् भोगानुपलप्स्यते कान् भोगानुपलप्स्यते
कान् भोगानुपलप्स्यते ये ममानुगता नित्यम् ये ममानुगता नित्यं ये ममानुगता नित्यं ये ममानुगता नित्यं प्रसादधनभोजनैः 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 अनुवृत्तिं ध्रुवं तेद्य अनुवृत्तिं ध्रुवं तेद्य अनुवृत्तिं ध्रुवं तेद्य अनुवृत्तिं ध्रुवं तेद्य Yeah. For others, if you are using Anuswaram rule, the Dhruvam Tedya will become Dhruvan Tedya. So it will become Anuvrittim Dhruvan Tedya. The Na sound is coming because of the Anuswaram rule. Kurvan Kurvantyanyamahibhritam. कुर्वन्त्यन्यमहीभृताम् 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 So the first word may be a little complex for some. So it is kurvan, one word. Tyanya is the second word. So it becomes kurvantyanya, kurvantyanya. You have to practice this like this. Kurvantyanya, then mahi britam. So in total it becomes kurvantyanya mahi britam. Asamyag vyayashilaistai. असम्यग्व्ययशीलैस्थैः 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 कुर्वद्भिः सततं व्ययम् कुर्वद्भिः सततं व्ययम् कुर्वद्भिः सततं व्ययम् कुर्वद्भिः सततं व्ययम् सञ्चितः सोऽति दुःखेन सञ्चितः स्तोति दुःखेन सञ्चितः स्तोति दुःखेन सञ्चितः स्तोति दुःखेन क्षयं कोशो गमिष्यति क्षयं कोशो गमिष्यति क्षयं कोशो गमिष्यति क्षयं कोशो गमिष्यति एतच्छ चान्यच्छ सततम् ये तच्छान् यच्छ सततम् ये तच्छान् यच्छ सततम् ये तच्छान् यच्छ सततम् चिन्तयामास पार्थिवः चिन्तयामास पार्थिवः चिन्तयामास पार्थिवः चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे तत्र विप्राश्रमाभ्यासे तत्र विप्राश्रमाभ्यासे तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्शसः वैश्यमेकं ददर्शसः वैश्यमेकं ददर्शसः वैश्यमेकं ददर्शसः सपृष्टस्तेन कस्त्वं भो सपृष्ठस्तेन कस्त्वम्भो सपृष्ठस्तेन कस्त्वम्भो सपृष्ठस्तेन कस्त्वम्भो हेतुश्चागमनेऽत्र कः हेतुश्चागमनेऽत्र कः हेतुश्चागमनेऽत्र कः हेतुश्चागमनेऽत्र कः सशोक इव कस्मात् त्वम् सशोक इव कस्मात् त्वम् सशोक इव कस्मात् त्वम्
सशोक इव कस्मात् त्वं दुर्मना इव लक्ष्यसे दुर्मना इव लक्ष्यसे दुर्मना इव लक्ष्यसे दुर्मना इव लक्ष्यसे इत्याकर्ण्यवचस्तस्य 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 भूपतेः प्रणयोदितम् भूपतेः प्रणयोदितम् भूपतेः प्रणयोदितम् भूपतेः प्रणयोदितम् प्रत्युवाच स तं वैश्यः प्रत्युवाच स तं वैश्यः प्रत्युवाच स तं वैश्यः प्रत्युवाच स तं वैश्यः प्रश्रयावनतो नृपम् प्रश्रयावनतो नृपम् प्रश्रयावनतो नृपम् प्रश्रयावनतो नृपम् वैश्यौवाच वैश्यवुवाच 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 समाधिर्नाम वैश्योः समाधिर्नाम वैश्योः समाधिर्नाम वैश्योः समाधिर्नाम वैश्योः मुत्पन्नो दनिनां कुले मुत्पन्नो धनिनां कुले मुत्पन्नो धनिनां कुले मुत्पन्नो धनिनां कुले For others, you can also do it as Samadhirnama Vaishyoham Utpanno Daninam Kule. You can also do it like that. You समाधिर्नाम वैश्योऽहम् उत्पन्नो धनिनां कुले समाधिर्नाम वैश्योऽहम् उत्पन्नो धनिनां कुले समाधिर्नाम वैश्योऽहम् उत्पन्नो धनिनां कुले पुत्रदारैर्निरस्तश्च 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 धनलोभादसाधुभिः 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 विहीनश्च धनैर्दारैः विहीनश्च धनैर्दारैः विहीनश्च धनैर्दारैः विहीनश्च धनैर्दारैः पुत्रैराधाय मे धनम् पुत्रैरादाय मे धनम् पुत्रैरादाय मे धनम् पुत्रैरादाय मे धनम् वनमभ्यागतो दुःखी वनमभ्यागतो दुःखी वनमभ्यागतो दुःखी वनमभ्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः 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 सोऽहं न वेद्मि पुत्राणाम् सोऽहं न वेद्मि पुत्राणाम् सोऽहं न वेद्मि पुत्राणाम् सोऽहं न वेद्मि पुत्राणाम् कुशलाकुशलात्मिकाम् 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 प्रवृत्तिं स्वजनानां च प्रवृत्तिं स्वजनानां च प्रवृत्तिं स्वजनानां च प्रवृत्तिं स्वजनानां च
दाराणां चात्र संस्थितः दाराणां च संस्थितः दाराणां चात्र संस्थितः दाराणां चात्र संस्थितः दाराणां चात्र संस्थितः किं नो तेषां गृहे क्षेमम् किं नु तेषां गृहे क्षेमं किं नु तेषां गृहे क्षेमं किं नु तेषां गृहे क्षेमम् अक्षेमं किं नु साम्प्रतम् अक्षेमं किं नु साम्प्रतम् अक्षेमं किं नु साम्प्रतम् अक्षेमं किं नु साम्प्रतम् कथं ते किं नु सद्वृत्ता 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 धुर्वृत्ता किं नु मे सुताः दुर्वृत्ताः किं नु मे सुताः दुर्वृत्ताः किं नु मे सुताः दुर्वृत्ताः किं नु मे सुताः राजोवाच